हरि ओम। देहि सौभाग्यम आरोग्यम देहि मे परमं सुखम रूपम देहि जयम देहि यशो देहि दुसो जहि या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। उपस्थिताः समेपि विद्वांसः अद्याहं पुनः प्रतिसप्ताहमिव अद्य कारक प्रकरणम् अध्यापयितुम् उपस्थितोऽस्मि। यथा भवन्तः जानन्ति गत सप्ताहे तृतीया कारकं यावत् कारक प्रकरणं जातम् आसीत्। अद्य चतुर्थ कारक प्रकरणे यत् चतुर्थी कारकं विद्यते तत्कारकतः आरभ्य एव अद्य पाठः भविष्यति। तत्र चतुर्थी विभक्ति ङेभ्यां भ्यस् इति सुप प्रत्ययानां चतुर्थी विभक्ति सुप्रत्ययानां कृते चतुर्थी विभक्तित्वेन व्यवहारः जायते। तत्र यथा भवद्भिः सर्वैः ज्ञायते एव यद् ङेभ्यां भ्यस् इत्यत्र हि ये प्रत्ययत्रयाः सन्ति तेषां प्रत्ययानां कुत्र कदा कः अर्थः इति विवेचनाय एव चतुर्थी कारक प्रकरणम् आरभ्यते आचार्यैः। किन्तु चतुर्थी कारक प्रकरणेपि द्विधा विभागः विद्यते। एकः विभागः कारक विभक्तेः अपरश्च विभागः उपपद विभक्तेः। एवं आहत्य कारक विभक्तेः कारक चतुर्थी विभक्तेः कः अर्थः इति सर्वप्रथमं विचारयितुं सूत्रं लिखितं कर्मणायम् अभिप्रैति ससम्प्रदानम्। अथ च ङेभ्यां भ्यस् इति चतुर्थी विभक्तित्वेन संकेतिताः ये प्रत्ययाः तेषां प्रत्ययानां विधानं तेषां प्रत्ययानाम् आगमनं क्रियां विनापि भवति अथ च क्रियाकारणेनापि भवति। तो यत्र क्रियाकारणेन इमे प्रत्ययाः केभ्यः अपि प्रातिपदिकेभ्यः कस्मादपि प्रातिपदिकात् भवन्ति परत्वेन तदा एतेषां चतुर्थी विभक्तित्वेन संकेतितानां प्रत्ययानां कः अर्थः भवितुमर्हति इति विचारयितुमेव अस्य प्रकरणस्य प्रारम्भः जातः। अतः अस्य प्रकरणस्य प्रथमं सूत्रं विद्यते यद् कर्मणा यम् अभिप्रैति स सम्प्रदानम्। कर्मणा यम् अभिप्रैति स सम्प्रदानम् इत्येकं सूत्रं। या संज्ञा सा फलवती इति धिया अनेन सूत्रेण या संप्रदान संज्ञा जायते तस्याः संप्रदान संज्ञायाः किं फलम् इति वक्तुम् अग्रिमं सूत्रं लिखितं चतुर्थी संप्रदाने। अर्थात् संप्रदानत्वम् उद्दिश्य चतुर्थी विभक्तित्वेन संकेतितानां प्रत्ययानां कस्मादपि प्रातिपदिकात् विधानं भवति। तत्र संप्रदान अर्थात् कारक चतुर्थी विभक्तेः संप्रदानमर्थः। यतो हि संप्रदाने चतुर्थी इत्यत्र संप्रदाने इति सप्तमी विद्यते। सप्तमीपि केषाञ्चित् मते वाचकता रूपा केषाञ्चित् मते च वाचकता रूपा विषयता एव। अर्थात संप्रदानवाचिका चतुर्थी विभक्ति संप्रदान निष्ठवाच्यता निरूपिता वाचकता चतुर्थी विभक्ति प्रत्ययत्वेन चतुर्थी विभक्तित्वेन संकेतिता हे प्रत्ययाः तेषु प्रत्ययेषु वाचकता विद्यते।
अर्थात संप्रदान रूपार्थस्य वाचकाः ते प्रत्ययाः भवन्ति, ते सुप प्रत्ययाः भवन्ति। तत्र वाक्यार्थ ज्ञाने पदार्थ ज्ञानं कारणमिति धिया यतः संप्रदानत्वम् उद्दिश्य चतुर्थी विभक्तेः विधानं भवति, अतः संप्रदान संज्ञायाः ज्ञानम् आवश्यकम्। अतः संप्रदान संज्ञा कुत्र भवति, संप्रदान संज्ञायाः निमित्तं किमस्ति, केन कारणेन कुत्र च संप्रदान संज्ञा जायते इति सर्वं विषयं प्रतिपादयितुं सूत्रं लिखितं कर्मणा यम अभिप्रैति स संप्रदानम्। कर्म अस्मिन् सूत्रे कर्मणा इत्येकं पदं, यम इति द्वितीयं पदं, अभिप्रैति इति तृतीयं पदं, स इति चतुर्थं पदं, संप्रदानम् इति पंचमं पदम्, एवं आहत्य पंचपदात्मकम् इदं सूत्रम्। कर्मणा इति तृतीयायाः एकवचनम् इदं रूपं, तत्र तो न काचित् विप्रतिपत्तिः। यम यत् पदं विद्यते तद उद्देश्यार्थकः, यम इति पदम् उद्देश्य रूपम् अर्थं कथयति, यम इति पदम् उद्देश्य रूपम् अर्थं बोधयति। अभिप्रैति इति आगतम्। अभिप्रैति इत्यत्र इण धातोः प्रथमायाः एकवचने एति इति रूपं भवति। एति इतः यन्ति इति, तो इणगतौ इत्यस्मात् धातोः प्रथमायाः एकवचने एति इति रूपं भवति। अभि इत्यत्र अत्र हि अभि उपसर्गः प्रा इत्युपसर्गः, तर्हि अभिप्रा इत्युपसर्ग विशिष्ट एति इति क्रियावाचकस्य रूपस्य समभिव्यहारे अभिप्रैति इति एकः शब्दः निष्पद्यते। तर्हि अभिप्रैति इत्यस्य शब्दस्य अर्थः कः? यद्यपि इण धातुः गत्यर्थकः, तथापि अभिप्रा इत्येतद् उपसर्ग कारणेन ईप्सित समानार्थकः अभिप्रैति शब्दः इति केनचित् आचार्येण उक्तम्। यद्यपि इण धातुः गत्यर्थकः, तथापि अभिप्रा इति उपसर्गबलात् अभिप्रैति इति शब्दः ईप्सित समानार्थकः। ईप्सित इत्यस्य कः अर्थः? क्रियाजन्य फलाश्रयः। अतः यतः ईप्सिति वारणार्थानाम् ईप्सितः इत्यस्मिन् सूत्रे ईप्सित पदस्य अर्थः उक्तः यद् क्रियाजन्य फलाश्रयः। एवं सति अभिप्रैति, यतः अभिप्रैति शब्दः ईप्सित शब्द समानार्थकः, एवं रीत्या अभिप्रैति शब्दस्यापि अर्थः भवति क्रियाजन्य फलाश्रयः। क्रियाजन्य फलाश्रयः इत्यर्थकः अभिप्रैति इति शब्दः। संप्रदानं तु प्रथमान्तं, यतो हि विधेयपरम्, अविधेयस्य तु प्रथमान्तत्वेनैव निर्देशः भवति संप्रदानमिति। संप्रदानमपि संज्ञाबोधकं पदम्। संज्ञा अत्र अन्वर्थ संज्ञा अस्ति अथवा नास्ति अन्वर्थ संज्ञा इति विचारः अग्रे आगमिष्यति। एवं सति सूत्रस्य अर्थः कः भवितुमर्हति? तो अभिप्रैति इत्य पदस्य अर्थः मया उक्तः यत् ईप्सित समानार्थकत्वात् क्रियाजन्य फलाश्रयः। यम इति पदम् उद्देश्य बोधकम्, अतः क्रियाजन्य फलाश्रयत्वेन उद्देश्यम्, क्रियाजन्य फलाश्रयत्वेन उद्देश्यम्। तो क्रियाजन्य फलाश्रयत्वेन तो केन उद्देश्यम्? तो कर्मणा उद्देश्यम्। तो क्रियाजन्य फलाश्रयत्वेन कर्मणा करणभूतेन कर्मणा यद उद्देश्यम् कर्तृवृत्ति इच्छा विषयत्वम्। तो क्रियाजन्य फलाश्रयत्वेन कर्तृवृत्ति इच्छा उद्देश्यत्वम्, यत्र कर्मणा इच्छा उद्देश्यत्वम् करणभूतेन कर्मणा यद उद्देश्यम् तस्य उद्देश्य भूतस्य संप्रदान संज्ञा भवति।
पुनः कथयामि। अभिप्रैति पदस्य अभिप्रैति पदम ईप्सित शब्द समानार्थक परः, अतः ईप्सित शब्दस्य अर्थः क्रियाजन्य फलाश्रयः, अतः अभिप्रैति पदस्यापि अर्थः ईप्सित जन्य क्रियाजन्य फलाश्रयः। एवं सति यमिति पदम उद्देश्य भूतम, एवं सति कर्मणा यम इत्यस्य एवं सति यम अभिप्रैति इत्यस्य अर्थः जातः यद क्रियाजन्य फलाश्रयत्वेन उद्देश्यम कर्तृवृत्ति इच्छा विषयः। यमिति उद्देश्य उद्देश्यता च विषयता एवं च क्रियाजन्य फलाश्रयत्वेन यह कर्तृवृत्ति इच्छा उद्देश्य विषयः किंतु कर्मणा उद्देश्य विषयः यह भवति तद उद्देश्य भूतस्य प्रातिपदिकस्य कर्म संप्रदान संज्ञा भवति। किंतु संप्रदान संज्ञा तत्र संप्रदानिति संज्ञा विषय उक्तम यदि सामान्यतया उच्यते यत् यद क्रियाजन्य फलाश्रयत्वेन कर्तृवृत्ति इच्छोद्देश्यम यत् क्रियाजन्य फलाश्रयत्वेन कर्तृवृत्ति इच्छोद्देश्यम यत् करणभूतेन कर्मणा यत् उद्देश्यम तस्य संप्रदान संज्ञा यदि उच्यते तदा अजांग्रामं नयति इत्यत्र ग्रामस्यापि संप्रदान संज्ञा भविष्यति। यतोहि कर्तृवृत्ति फलाश्रयत्वेन इच्छुक्तो कर्म तत्र कर्मबोधक अकथितं चैतन्येन सूत्रेण कर्म संज्ञा जाता अजापदस्य कर्ता तत्र देवदत्तः वर्तते। तर्हि देवदत्त वृत्तिया इच्छा यद मदजन्य यद अजायाः संयोगः ग्रामेण सह भवतु इत्याकारिका इच्छा। अतः क्रियाजन्य क्रिया तत्र गमनादि रूपा क्रिया तो क्रियाजन्य फलाश्रयत्वेन यद उद्देश्यम कर्मणा यद उद्देश्यम तो कर्मणा अजारूप कर्मणा यद उद्देश्यं ग्रामिति उद्देश्यम अतः ग्राम पदस्यापि संप्रदानत्वापत्ति स्यात् इति मनस निधाय केनचिदाचार्येण उक्तम यत् संप्रदानम इत्यत्र हि सम उपसर्गक प्रा उपसर्गक दा धातोः लिट् प्रत्यय कृते सति संप्रदान इति शब्दः निष्पद्यते सम्यक् प्रदीयते यस्मै तत् संप्रदानम। तो यतः संज्ञाभूतं यत् पदम संप्रदानिति पदम तस्मिन् संज्ञाभूते संप्रदानिति पदे दाधातोः प्रविष्टत्वात् दाधातोः कुक्षितया संप्रदान संज्ञा कुक्षि प्रविष्टत्वात् एवं अर्थः करणीयः यद दाधात्वर्थ क्रिया निरूपितं यत् कर्म तत्कर्मणा कर्तृवृत्ति यद यह इच्छा कर्तृवृत्ति इच्छोद्देश्यं यत् तस्य संप्रदान संज्ञा। एवं सति देवदत्तः अजांग्रामं नयति इत्यत्र दाधातोः न विद्यते अतः न ग्रामस्य संप्रदानत्वापत्तिः किंतु देवदत्तः किंतु राजा विप्राय गाम ददाति इत्यत्र विप्रस्यैव संप्रदान संज्ञा भविष्यति। अत्र हि दाधातोः अर्थः स्वस्वत्व निवृत्ति पूर्वक परस्वत्व उत्पत्ति अनुकूलो व्यापारः। तत्र तत्र स्वस्वत्व निवृत्ति पूर्वक परस्वत्व उत्पत्ति अनुकूलो व्यापारः दाधात्वर्थः यतः विद्यते। अतः दाधात्वर्थ क्रिया निरूपितं यत् कर्म तो दाधात्वर्थ क्रिया निरूपितं कर्म विद्यते गो इति तेन गोरूप कर्मणा कर्तृवृत्तिच्छा उद्देश्यमस्ति विप्रः कर्तृभूतं यद राजनपदमिति तदवृत्तिच्छा उद्देश्यं विप्र इति। अतः विप्रस्य उद्देश्यत्वात् संप्रदान संज्ञा चतुर्थी संप्रदाने इत्यनेन सूत्रेण चतुर्थी विभक्ति जायते। तो विप्राय गाम ददाति इत्यादि स्थले
विप्रपदात् चतुर्थी विभक्ति भवति। अत्र हि यतः उद्देश्य भूतस्य विप्रपदस्य संप्रदान संज्ञा जाता, यतः इयं संज्ञा न शब्दस्य संज्ञा किंतु अर्थस्य संज्ञा, अतः उद्देश्य रूपार्थ वाचकस्य प्रातिपदिकस्य यतः यतो हि संज्ञा शब्दस्यापि संज्ञा भवति, काचित् संज्ञा शब्दस्य काचित् संज्ञा अर्थस्य, इयं हि अर्थस्य संज्ञा, अतः उद्देश्य रूपार्थ बोधकस्य प्रातिपदिकस्य संप्रदान संज्ञा भवति। अतः प्रातिपदिक पदोत्तर चतुर्थ्याः ङे विभक्तेः उद्देश्यत्वम् अर्थः जायते इति सूत्रस्य सामान्यः अर्थः सामान्या व्याख्या च भवति। परञ्च अत्र विचारणीयं मुख्यः विषयः वर्तते। अत्र विचारणीयं यद् अभिप्रैति इत्यस्य अर्थः अभिप्रैति इत्यस्य अर्थः अस्माभिः कः अर्थः उक्तः, न स्वकपोल कल्पनया उक्तः, स्वयमेव आचार्येण लिखितम् एकस्मिन् ग्रन्थे प्रामाणिके काशिकायां लिखितं यद् साक्षात् काशिकायाः काशिका ग्रन्थस्य या पंक्तिः विद्यते तां पंक्तिमेव साक्षात् उच्चारयामि। तत्र लिखितम् आचार्येण यद् अभिप्राइण इत्यस्य ईप्सित समानार्थकः अभिपूर्वो हि इण ईप्सितिना समानार्थः इति तस्य पंक्तिः विद्यते। अभिपूर्वो हि इण ईप्सितिना समानार्थः अभिप्रेतम् इत्युक्ते ईप्सितम् इति गम्यते इति ग्रन्थस्य पंक्तिः। तो एतेन किमागतं कि अभिपूर्वो हि इण ईप्सितिना समानार्थः अथ च अभिप्रेतम् इत्युक्तम् ईप्सितम् इति गम्यते। अर्थात अभिप्रैति इत्यस्य अर्थः ईप्सितम्, ईप्सितस्य अर्थः वारणार्थानाम् ईप्सितः इत्यस्मिन् सूत्रे ईप्सित पदस्य अर्थः उक्तः क्रियाजन्य फलाश्रयः। यम पदम् उद्देश्य भूतम् त क्रियाजन्य फलाश्रयत्वेन उद्देश्यम्। त क्रियाजन्य फलाश्रयत्वेन उद्देश्यम् कस्य उद्देश्यम् त कर्तृवृत्ति इच्छोद्देश्यम्। एवं सति कर्मणायम अभिप्रैति संप्रदानमिति सूत्रस्य कः अर्थः निर्गतः यद् कर्तृवृत्ति फलाश्रयत्वेन इच्छोद्देश्यस्य कर्तृवृत्ति फलाश्रयत्वेन इच्छोद्देश्यस्य संप्रदान संज्ञा। यदि कर्तृवृत्ति फलाश्रयत्वेन कहते हैं ईप्सितः इत्यस्य अर्थः या अभिप्रैत इत्यस्य अभिप्रैत इत्यस्य अर्थः धातु क्रियाजन्य फलाश्रयः। यम इति उद्देश्यवाचकं पदम् अतः क्रियाजन्य फलाश्रयत्वेन उद्देश्यम् केन उद्देश्यं तो कर्तृवृत्ति इच्छोद्देश्यं। कर्ता अत्र अवश्यमेव भवितव्यम्। एवं सति कर्तृवृत्ति फलाश्रयत्वेन इच्छोद्देश्यं यत् तस्य संप्रदान संज्ञा यदि एवं उच्यते तर्हि कर्म संप्रदानयोः सांकर्यापत्तिः। यतो हि कर्मणः अपि इदमेव लक्षणं यद् कर्तृवृत्ति व्यापार प्रयोज्य फलाश्रयत्वेन इच्छोद्देश्यम्। तो कर्तृवृत्ति व्यापार प्रयोज्य फलाश्रयत्वेन इच्छोद्देश्यम् यदि कर्मत्वं भवति इच्छोद्देश्यस्य कर्म संज्ञा एवमेव क्रियाजन्य फलाश्रयत्वेन कर्तृवृत्ति इच्छोद्देश्यस्य संप्रदान संज्ञा तदा कर्म संप्रदानयोः सांकर्यापत्तिः। अतः इयं सांकर्यापत्तिः अवश्यमेव वारणीया। अवश्यमेव एवं भूतं लक्षणं कर्तव्यं संप्रदानस्य येन कर्मणा सह सांकर्यं न स्यात्। एवं सति
यदा सांकर्यापत्ति जाता उभयोः लक्षणयोः कर्म संप्रदानयोः तदा केन रीत्या वारणं कर्तव्यं तर्हि वारणस्य नाना उपायाः सन्ति। अहं क्रमेण उपायान् कथयामि। भवतु निरुक्तं संप्रदानत्वं कर्मत्वाविशेषः, अर्थात कर्मत्व समानार्थकः, कर्म लक्षण समानार्थकः, किंतु कर्मपदेन क्रियाजन्य फलाश्रयत्वेन इच्छा उद्देश्यत्वमेव क्रियाजन्य फलभागितया इच्छा उद्देश्यत्वमेव संप्रदानत्वं, किंतु कर्म संज्ञा क्रियाजन्य फलाश्रयत्वेन अनीप्सितस्यापि भवति। अर्थात कर्म इच्छा घटितमपि कर्म संज्ञा च इच्छा अघटितस्यापि भवति। ग्रामं गच्छति तृणं स्पृशति इत्यत्र तृणस्य कर्म संज्ञा तृणस्य कर्म संज्ञा अनीप्सितत्वादेव भवति। क्रिया कर्तृवृत्तिया इच्छा तदिच्छोद्देश्य तद फलाश्रयत्वेन इच्छोद्देश्यत्वाभावेपि इच्छा विषयत्वाभावेपि तृणादीनां यतः कर्मत्वं भवति, कर्म संज्ञा भवति। एवं सति कर्मणः लक्षणे इच्छा निवेशो न कर्तव्यः। तो यदा कर्मणः लक्षणे या कर्म लक्षणे इच्छा निवेशः न क्रियते तदा सुतरामेव भेदः अवगम्यते। यद संप्रदान लक्षणं इच्छा घटितं वर्तते, कर्म लक्षणं च इच्छा अघटितं वर्तते। एवं सति उभयोर्भेदः जायते। परंच यदि इच्छायाः निवेशः न क्रियते चेत कर्म लक्षणे तदा कर्तुरीप्सिततमं कर्म इति सूत्रस्यैव वैयर्थ्यापत्तिः। यतोहि अनीप्सितस्य कर्तृवृत्ति इच्छोद्देश्यस्य यत्र विषयता न उद्देश्यताख्या विषयता यत्र न विद्यते, अनीप्सितं यद् विद्यते तस्य यदि कर्म संज्ञा क्रियते तस्यैव मात्र कर्म संज्ञा क्रियते। इच्छा घटितं कर्म लक्षणं न स्वीक्रियते चेत तदा कर्तुरीप्सिततमं कर्म इति सूत्रस्य वैयर्थ्यापत्तिः। अतः उभयोः कर्म लक्षणमपि इच्छा घटितमेव भवितव्यम्। तो एवं सति यदि कर्म लक्षणमपि इच्छा घटितमेव स्वीक्रियते, संप्रदान लक्षणमपि इच्छा घटितत्वमेव स्वीक्रियते, तदा पुनः कर्म संप्रदान लक्षणयोर्मध्ये सांकर्यापत्ति रूपः दोषः तादवस्थः एव। यदि एवं उच्यते यद फलाश्रयत्वेन अनभिप्रेतस्यापि, अर्थात फलाश्रयत्वेन क्रियाजन्य फलभागितया इच्छा अविषयत्वस्य अथ च इच्छा विषयत्वस्य च पृथक पृथक कर्म लक्षणम्, अर्थात तथायुक्तं च अनीप्सितम् इत्यनेकं कर्म लक्षणं घटितं यत् कर्म लक्षणं फलति तस्मिन् कर्म लक्षणे अनिच्छायाः निवेशः क्रियते। कर्तुरीप्सिततमं कर्म इत्यनेन यद् कर्म लक्षणं फलितं भवति तस्मिन् लक्षणे इच्छायाः निवेशः क्रियते। यदि एवं क्रियते तदा कर्तुरीप्सिततमं कर्म इत्यनेन अनुशासनेन फलितं यद् कर्म लक्षणं तत्कर्म लक्षणेन सह संप्रदान लक्षणस्य सांकर्यापत्तिः उभयोः इच्छा घटितत्वात्। यदि वारणाय सांकर्यापत्ति रूप दोष वारणाय
कश्चन यदि उपायः क्रियते अन्यः स च उपायः अस्ति यद् धात्वर्थतावच्छेदकफलशालित्वेन धात्वर्थतावच्छेदकफलाश्रयत्वेन इच्छोद्देश्यत्वं कर्मत्वं धात्वर्थतावच्छेदकफलशालित्वेन इच्छोद्देश्यत्वं कर्मत्वं ततः पूर्वम् इदमपि ज्ञातव्यं यद् इच्छा घटितं कर्म लक्षणम् आवश्यकम् अन्यथा ग्रामं गच्छन् मार्गे मृतः इत्यत्र ग्रामस्य कर्म संज्ञा न भवितुमर्हति। अतः ग्रामस्य कर्म संज्ञाकरणाय कर्मलक्षणेऽपि इच्छायाः निवेशः आवश्यकः भवतु। इच्छानिवेशे कृति कर्मसम्प्रदानलक्षणयोः सांकर्यापत्तिरूपः दोषः तादवस्था। एवं सति यदेवं कथ्यते यद् धात्वर्थतावच्छेदकफलशालित्वेन यदिच्छा उद्देश्यत्वं तद् कर्म भवति। तदनवच्छेदकफलशालित्वेन अर्थात धात्वर्थतानवच्छेदकफलशालित्वेन यदिच्छा उद्देश्यत्वं तत्संप्रदानत्वं। किंतु विप्रायगाम ददाति इत्यत्र अस्य लक्षणस्य समन्वयः कर्तव्यः। तत्र दाधातोः अर्थः स्वस्वत्व निवृत्ति पूर्वक परस्वत्व उत्पत्ति अनुकूलो व्यापारः अयम् अर्थः न स्वीक्रियते। किंतु स्वस्वत्वध्वंसावच्छिन्न त्यागः एव दाधातु अर्थः स्वीक्रियते। या स्वस्वत्व निवृत्ति पूर्वक त्यागः या स्वस्वत्व निवृत्तिरेव तदेव उक्तं स्वस्वत्व ध्वंसावच्छिन्न त्यागः। तो यदा दाधातोः अर्थः स्वस्वत्व ध्वंसावच्छिन्नः त्यागः क्रियते अथ च कर्मणः स्वरूपम् उच्यते यद् धात्वर्थतावच्छेदकफलशालित्वं धात्वर्थतावच्छेदकफलशालित्वेन इच्छा उद्देश्यत्वं कर्मत्वं धात्वर्थतानवच्छेदकफलशालित्वेन इच्छा उद्देश्यत्वं संप्रदानत्वम्। एवं सति सांकर्यापत्तिर्नास्ति यतो हि समन्वयः क्रियते विप्रायगाम ददाति इत्यत्र या पूर्वं विप्रायगाम ददाति इत्यत्र समन्वयः क्रियते धात्वर्थतावच्छेदकफलशालित्वेन इच्छा उद्देश्यत्वम्। अत्र धातुः दाधातुः तद्धात्वर्थतावच्छेदकफल तस्वस्वत्वध्वंसावच्छिन्नो त्यागः। तत्र फलं विद्यते स्वस्वत्वध्वंसः भवति। किं गवि यः दानं करोति तन्निरूपितम् अपि स्वत्वं विद्यते। गवि स्वत्वं विद्यते यः दानं करोति तदपेक्षयापि गवि च स्वत्वं विद्यते यः गां स्वीकरोति तदपेक्षयापि तन्निरूपितमपि स्वत्वं विद्यते। किन्तु अत्र स्वस्वत्वध्वंसावच्छिन्न त्यागः तस्वस्वत्वध्वंसः एव धात्वर्थतावच्छेदकफलम् धात्वर्थतावच्छेदकफलं स्वस्वत्वध्वंसत्वं। ध्वंसः कुत्र विद्यते अर्थात गवि विद्यते। यतो हि यः जनः दानं करोति तन्निरूपितं यद् स्वत्वं गवि विद्यते तस्य स्वत्वस्य ध्वंसः भवति। एवं सति धात्वर्थतावच्छेदकफलशालित्वेन इच्छा उद्देश्यत्वं गवि विद्यते। अतः गोः इत्यस्य गोपदस्य कर्म संज्ञा धात्वर्थतानवच्छेदकफलशालित्वेन इच्छा उद्देश्यत्वं। तो धात्वर्थतावच्छेदकफलशालि
धात्वर्थतावच्छेदक धात्वर्थतानवच्छेदक फलशालित्वेन इच्छा उद्देश्यता विद्यते कुत्र विप्रैत्यस्मिन् पदे। अर्थात विप्रे विद्यते धात्वर्थतानवच्छेदक फलशालित्वेन इच्छा उद्देश्यत्वम्। यदि धात्वर्थतावच्छेदक फलशालित्वेन इच्छा उद्देश्यता गवि वर्तते तर्हि धात्वर्थतावच्छेदक फलं तु जायते स्वस्वत्व ध्वंसत्वं तदनवच्छेदक फलं कश्चित् किंचित् उदासीन फलं तदफलशालित्वेन इच्छा उद्देश्यता कुत्र विप्रपदे। अतः विप्र इत्यस्य संप्रदान संज्ञा गो इत्यस्य च कर्म संज्ञा एवं सति उभयोः कर्म संप्रदानत्वयोः या कर्म संप्रदानयोर्लक्षणे सांकर्यन्नास्ति। तर्हि लक्षणस्य स्वरूपं किमागतम्? यद् धात्वर्थतावच्छेदक फलशालित्वेन इच्छोद्देश्यत्वं कर्मत्वं धात्वर्थतानवच्छेदक फलशालित्वेन इच्छोद्देश्यत्वं संप्रदानत्वम्। परंतु एतादृश लक्षण स्वीकारे यह सांकर्यापत्ति रूपः दोषः आसीत् तस्य दोषस्य वारणं विप्रायगाम ददाति इत्यत्र दाधातोः यदा अर्थः भवद्भिः स्वीकृतः स्वस्वत्व ध्वंसावच्छिन्न त्यागः तदा एव सांकर्यापत्ति रूपस्य दोषस्य वारणं जातम्। किन्तु विचारयतु कस्मिंश्चिदपि वस्तुनि यन्निरूपितं स्वत्वं विद्यते तद वस्तुनिष्ठ स्वत्वस्य ध्वंसः कारणद्वयेन भवति। एकं कारणमस्ति यद् तस्मिन् वस्तुनि यन्निरूपितं स्वत्वमस्ति सः जनः तद वस्तु त्यागं करोति या तस्य वस्तुनः त्यागं करोति तद वस्तु त्यज्यते। एवं रीत्यापि तद व्यक्ति निरूपितं यद् स्वत्वं तद स्वत्वस्य ध्वंसः जायते। अथ च वस्तुनि या वस्तु उपयोग योग्य नास्ति चेत् किंचिदपि वस्तु उपयोग योग्य नास्ति तदा सः जनः उपेक्षया वस्तु त्यज्यते। यदा उपेक्षया अपि वस्तु त्यज्यते चेत् तदानीन्तनकालेपि तस्याम् अवस्थायामपि तद्व्यक्ति निरूपितं यद् स्वत्वमासीत् तस्मिन् वस्तुनि तत्स्वत्वस्य ध्वंसः जातः। एवं सति यद् दानस्थले अपि चतुर्थी भविष्यति। अथ च उपेक्षया यत्र वस्तु त्यागः उपेक्षया यत्र वस्तु त्यज्यते तत्रापि चतुर्थ्यापत्तिः स्यात् चतुर्थ्यापत्तिर्भविष्यति तत्रापि संप्रदानत्वं भविष्यति। अतः दाधातोः अर्थः स्वस्वत्व ध्वंसावच्छिन्न त्यागः अर्थः न करणीयः। किन्तु कः अर्थः करणीयः? उपेक्षा स्थले दानस्य व्यवहारः न स्यात्। एतदर्थं दाधातोः अर्थः स्वस्वत्व निवृत्ति पूर्वक परस्वत्व उत्पत्ति अनुकूलो व्यापारः स्वीकर्तव्यः। तो यदा दाधातोः अर्थः स्वस्वत्व निवृत्ति पूर्वक परस्वत्व उत्पत्ति अनुकूलो व्यापारः स्वीक्रियते तदा उपेक्षया यदवस्तु त्यज्यते तदवस्तुनः कृते तदवस्तुनिष्ठं यद् स्वत्वं तन्निष्ठ स्वत्व ध्वंसमादाय संप्रदानस्य व्यवहारः न भवति। यतोहि परस्वत्वस्य उत्पत्तिर्न जाता। परिनिरूपितं यद् स्वत्वं तन्निरूपित स्वत्वं नागतम्।
एवं सति उपेक्षा स्थले संप्रदानता न भवति। यदा च उपेक्षा स्थले संप्रदानतायाः वारणाय दाधातोः अर्थः स्वस्वत्व निवृत्ति पूर्वक परस्वत्युत्पत्त्यनुकूलो व्यापारः क्रियते स्वीक्रियते वा तदा पुनः सांकर्यापत्तिः भविष्यति। यतोहि धात्वर्थतावच्छेदक फलशालित्वेन इच्छोद्देश्यत्वमेव कर्मत्वम् इति उक्तम्। धात्वर्थता नवच्छेदक फलशालित्वेन इच्छोद्देश्यत्वमेव संप्रदानत्वम् उक्तम्। तत्र हि यदि धात्वर्थतावच्छेदक फलशालित्वेन इच्छोद्देश्यत्वं तर्हि परस्वत्युत्पत्तिरपि धात्वर्थतावच्छेदक फलशालित्व कुक्षिप् परस्वत्तोत्पत्तिरपि या परसत्तोत्पत्तेः अपि धात्वर्थतावच्छेदक फलशाली कुक्षित्वेन प्रवेशः जातः। यदा च परस्वत्वस्य धात्वर्थतावच्छेदक फलशालित्वेन फलशालित्वेन प्रवेशो जातः चेत् तदा पुनः उभयोः सांकर्यापत्तिः अर्थात कर्मस्थले संप्रदान संज्ञा अथवा संप्रदान स्थले कर्म संज्ञा। अतः किं करणीयम् एतावत् पर्यन्तम् उभयोः सांकर्यापत्ति रूपः न वारितः। अतः किं कर्तव्यं ततः पुनः लक्षणे परिवर्तनं कर्तव्यं। तत्र पूर्वं पूर्वं विषयः कश्चन श्रोतव्यः, कश्चित् विषयः श्रोतव्यः। यद् विप्रायगां ददाति इत्यस्मिन् स्थले वस्तुतः भवति किं, तात्पर्यं किम् अस्ति? गविस्वत्वं विद्यते। राजनिरूपितं राजा विप्रायगां ददाति इत्यत्र है। राजनिरूपितमपि स्वत्वं गवि विद्यते, किन्तु यदा राजनिरूपितस्य स्वत्वस्य निवृत्तिः भवति, निवृत्त्यनन्तरमेव विप्रनिरूपित स्वत्वस्य उत्पत्तिर्भवति। यदि विप्रः तां गां न स्वीकरोति तदा विप्रनिरूपित स्वत्वस्य उत्पत्तिर्न भविष्यति। भवतु राजनिरूपित स्वत्वस्य निवृत्तिः, किन्तु विप्रः चेत् तदस्थले तां गां न स्वीकरोति चेत् तदा विप्रनिरूपित स्वत्वस्य उत्पत्तिर्नैव भविष्यति। अतः गो विप्रयोः मध्ये अपि कश्चन संबंधः। गोविप्रयोः मध्ये संबंधः अस्ति निरूपकत्व संबंधः। राजन गोमध्ययोः अपि गोपदार्थमध्ययोरपि सम्बन्धः, सः अपि सम्बन्धः निरूपितत्वरूपः। सः सम्बन्धः निरूपितत्वरूपः। यतोहि राजनिरूपितं स्वत्वं गवि विद्यते। एवमेव गविनिष्ठा गोनिष्ठा यद् स्वत्वं तत् स्वत्वस्य निरूपकता विद्यते कुत्र विप्रपदार्थे। अतः एकत्र निरूपितत्वम् एकत्र च निरूपकत्वम् इति वस्तुस्थितिः तत्र विद्यते। एवं सति दाधातोः अर्थः सः एव स्वीक्रियते स्वस्वत्व निवृत्ति पूर्वक परस्वत्वोत्पत्ति अनुकूलो व्यापारः। किन्तु कर्मणः तत्र स्वरूपम् एवं कर्तुं शक्यते यद् फलाश्रयतया इष्टत्वं कर्मत्वं, फलसंबन्धितया इष्टत्वं संप्रदानत्वम्। उभयोः लक्षणद्वयमपि इच्छा घटितं वर्तते, किन्तु फलाश्रयतया इष्टत्वं, फलाश्रयतया इच्छा उद्देश्यत्वम् अथ च फलसंबन्धितया इच्छा उद्देश्यत्वम्। तत्र फलमस्ति विप्रायगां ददाति इत्यस्मिन् स्थले
फलम अस्ति स्वस्वत्व निवृत्ति पूर्वक परस्वत्वोत्पत्ति अनुकूलो व्यापार इत्यत्र परस्वत्वोत्पत्ति रूपम फलम तत् फलाश्रयतया इच्छा उद्देश्यम अस्ति तत् फलाश्रयतया इच्छा उद्देश्यम गोपदम अतः गो इत्यस्य कर्म संज्ञा अथ च फल संबंधितया अर्थात गोनिष्ठम यत फलम स्वत्व रूपम फलम तद फल संबंधितया यद इच्छा उद्देश्यम तद इच्छा उद्देश्यस्य संप्रदान संज्ञा। तो गोनिष्ठम यद स्वत्व रूपम फलम तत्स्वत्व रूपस्य फलस्य निरूपकः विप्रः इति अतः निरूपकत्वेन निरूपकतया गोनिष्ठम यद फलम कर्मनिष्ठम यद फलम तदफल निरूपकतया इच्छा उद्देश्यता विप्रे विद्यते अतः विप्रपदस्य संप्रदान संज्ञा एवं सति कर्म संप्रदानयोः यह सांकर्यापत्ति रूपः दोषः आसीत् सः सांकर्यापत्ति रूपः दोषः इदानीं यद्यपि स्थूलतया न विद्यते किंतु विचार्यतां चिन्तयन्तु यद किम आश्रयत्वं संबंधः अस्ति न वा यतो हि फलाश्रयतया इच्छा उद्देश्यत्वम् अथ च फल संबंधितया तत्र संबंधितया इत्यत्र संबंधः कः सः एव संबंधः फलाश्रय स्थले अथवा फलाश्रय स्थले यह संबंधः तद भिन्न संबंधः स्वीक्रियते। एवं सति एवं वक्तव्यम यद धात्वर्थ यद फला कर्म स्थले यह संबंधः तद भिन्न संबंधः स्वीक्रियते। एवं सति किं भविष्यति यद धात्वर्थतावच्छेदक फलाश्रयत्व भिन्न फल संबंधितया इच्छोद्देश्यत्वं संप्रदानत्वम्। तो धात्वर्थतावच्छेदक फलाश्रयत्व भिन्न फल विप्रायगाम ददाति इत्यत्र धात्वर्थतावच्छेदक फलम आश्रयत्वमेव तद आश्रयत्व रूप संबंध आश्रयत्व रूप यह संबंधः तद संबंध भिन्न यह संबंधः तद संबंधतया इच्छा उद्देश्यता यत्र वर्तते तस्य संप्रदान संज्ञा भवति। एवं सति विप्रायगाम ददाति इत्यत्र गो इत्यस्य कर्म संज्ञा भविष्यति यतो हि फलाश्रयत्वेन इच्छा उद्देश्यता विवर्तते अथ च तत्र ही यह संबंधः तद भिन्न संबंधः निरूपकत्व संबंधः तत्संबंधेन इच्छोद्देश्यता वर्तते इच्छोद्देश्यता वर्तते विप्रे अतः विप्रस्य संप्रदान संज्ञा। एवं सति कर्म संप्रदानयोः यह परस्पर सांकर्यापत्ति यह परस्परं मिश्रणं प्राप्तं तद मिश्रणं तद सांकर्यं नास्ति परंच यदि एवं उच्यते यदि यत धात्वर्थतावच्छेदक फलाश्रयत्व भिन्न फल संबंधितया इच्छोद्देश्यत्वं तदा पत्ते सेते इत्यत्र पतिपदस्य कथम संप्रदान संज्ञा यतो हि अकर्मक स्थले धात्वर्थतावच्छेदक फलस्यैव अप्रसिद्धि शयन सेते इत्यत्र सिंह धातुः अकर्मकः अकर्मक स्थले धातो सिंह धातोः कर्मकत्वेन धात्वर्थतावच्छेदक फलस्यैव अप्रसिद्धि धात्वर्थतावच्छेदक फलाश्रयत्व भिन्न यदा च धात्वर्थतावच्छेदक फलस्य अप्रसिद्धि
तदा धात्वर्थतावच्छेदक फलाश्रयत्व भिन्न फलस्यापि अप्रसिद्धिरेव एवं सति पत्ये सेते इत्यत्र हि पत्युः इत्यत्र पत्युः इत्यस्य संप्रदानत्व अनुपपत्तिः संप्रदान संज्ञा न भविष्यति। एवमेव एवं सति एतादृश स्थले किं कर्तव्यं तत्र इदमेव तत्र समाधानं कर्तव्यं यद् संप्रदानत्व लक्षणे धात्वर्थतावच्छेदक फलाश्रयत्व भिन्न फल संबंधितया इष्टत्वं संप्रदानत्वं नोच्यते न उच्यते न स्वीक्रियते। धात्वर्थतावच्छेदक फलाश्रयत्व भिन्न फल संबंधितया इच्छोद्देश्यत्वं संप्रदानत्वं न स्वीक्रियते किंतु किं स्वीक्रियते धात्वर्थतावच्छेदक भिन्न फलाश्रयतया धात्वर्थतावच्छेदक भिन्न फलाश्रयतया इच्छोद्देश्यत्वं तत्र पत्ये सेते इत्यत्र हि धात्वर्थतावच्छेदकं किं विद्यते शयनत्वादिकं विद्यते धात्वर्थतावच्छेदकं तद भिन्नं फलं प्रीतिरूपं फलं तद फलाश्रयत्वेन उद्देश्यम् इच्छोद्देश्यं पतिरिति। अतः पतिपदस्य संप्रदान संज्ञा सति पत्युः पत्ये सेते इत्यत्र हि पतिपदस्य संप्रदान संज्ञा। एवं सति एतावत् पर्यन्तम् एतावता व्याख्यानेन इदमेव एतावता व्याख्यानेन अयमेव निष्कर्षः यद् संप्रदानत्वस्य स्वरूपम् इदमेव वक्तव्यं यद् धात्वर्थतावच्छेदक भिन्न फलाश्रयतया इच्छोद्देश्यत्वं संप्रदानत्वम् इदमेव लक्षणम् एतावता व्याख्यानेन निर्गच्छति। पुनः कथयामि धात्वर्थतावच्छेदक भिन्न फलाश्रयतया इच्छोद्देश्यत्वं संप्रदानत्वम् इति संप्रदानत्वस्य स्वरूपम् इदानीम् आगतम्। धात्वर्थतावच्छेदक भिन्न फलाश्रयतया इच्छोद्देश्यत्वं संप्रदानत्वम् इति लक्षण स्वीकारे कर्मलक्षणेन सह अस्य संप्रदान लक्षणस्य सांकर्यापत्ति रूपः दोषः नैव भवति। अतः इदमेव लक्षणं स्वीकर्तव्यं यद्यपि संप्रदानत्व स्वरूप निर्धारणे अग्रिममपि व्याख्यानं विद्यते किंतु विस्तारभिया इदानीं तद् व्याख्यानं नोपस्थाप्यते। तो यदा च धात्वर्थतावच्छेदक भिन्न फलाश्रयतया इच्छोद्देश्यत्वं संप्रदानत्वं स्वीक्रियते तदा सकर्मकस्थले अकर्मकस्थले च उभयत्र स्थले संप्रदान संज्ञा भविष्यति। क्रिययायम् अभिप्रैति स संप्रदानम् इत्यस्य वार्तिक अकर्मकस्थलस्य कृते यद् वार्तिकम् उक्तं तद्वार्तिकमपि नावश्यकम्। भाष्यकारेणापि इदं वार्तिकं प्रत्याख्यातं यतोहि पूर्वाचार्यैः संप्रदान शब्दे सम्यक् प्रदीयते यस्मै तत् संप्रदानम् इति विग्रहं कृत्वा अन्वर्थ संज्ञा स्वीकृता। अतः अस्य वार्तिकस्य आवश्यकता जाता किंतु भगवता भाष्यकारेण संदर्शन प्रार्थना अध्यवसायात्मिका या क्रिया गम्यमाना प्रतीयमाना या क्रिया तादृश क्रिया निरूपितं कर्मत्वं शयनादिकं विद्यते। तत्शयनस्य उद्देश्यं फति इति। अतः सूत्रेणैव संप्रदान संज्ञा भविष्यति।
वार्तिक इदम अनुशासनम इदम वार्तिकम नावश्यकम अथवा यद मया संप्रदानस्य स्वरूपम उक्तम धात्वर्थतावच्छेदक भिन्न फलाश्रयतया इच्छोद्देश्यत्वं संप्रदानत्वं तत्र धातुपदेन सकर्मक धातुः स्यात् अकर्मक धातुः वा स्यात् तत्र निर्देशः नास्ति। अतः सकर्मक कर्मक उभय स्थले धात्वर्थतावच्छेदक भिन्नं यत् फलम् धात्वर्थतावच्छेदकं यत् तद भिन्न फलाश्रय त्रया इच्छोद्देश्यत्वम् एतादृश लक्षण स्वीकारे न स्वीकारे वार्तिक रूपस्य अनुशासनस्य आवश्यकता न प्रतिभाति। अतः विप्रायगाम ददाति इत्यत्र विप्रत्यय संप्रदान संज्ञा यतः अनभिहिते इत्यस्य अधिकारः आगच्छति अस्मिन् सूत्रे। अतः यदा केनचित् कारणेन संप्रदानम् उक्तं भविष्यति चेत् संप्रदानम् उक्तं भवति चेत् तदा तत्र संप्रदानत्वम् उद्दिश्य विधीयमाना या चतुर्थी विभक्तिः तस्याः चतुर्थी विभक्तेः विधानं नैव जायते। तद विषयस्य स्फोरणाय एव उच्यते यद दीयते अस्मै दानीयः विप्रः। दीयते अस्मै इति विग्रहेण इदमेव प्रतिपादितम् इदमेव ध्वनितं यद दानीयः इत्यत्र यः अनियर प्रत्ययः सः संप्रदाने अर्थे यद्यपि धात्वाधिकारे ये प्रत्ययाः भवन्ति ते तु सकर्मकेभ्यः धातुभ्यः अकर्मकेभ्यः धातुभ्यः कर्मणि कर्तरि भावे च एव भवन्ति। संप्रदाने अर्थे कथम अनियर प्रत्ययः भवितुमर्हति तव्यतनीयरः यतो इत्यस्मिन् सूत्रे भावकर्मणो इत्यस्य अधिकारः तथापि कृत्यलुटो बहुलम् इत्येकम् अनुशासनमस्ति। येन अनुशासनेन इदं ज्ञाप्यते यद् कृत्यलुटाः प्रत्ययाः यस्मिन् अर्थे विहिताः तद् भिन्नेपि अर्थेपि भवन्ति। तो यद्यपि कर्मणि कर्तरि भावे च कृत्यलुट प्रत्ययाः विहिताः किन्तु तद् भिन्ने अर्थे संप्रदाने अर्थे अस्य कदाचित् करणे अर्थेपि भवन्ति भवति अनियर भवन्ति कृत्यलुट प्रत्ययाः अत्र हि संप्रदाने अर्थे अनियर प्रत्ययः। तो यतः अनियर प्रत्ययेन संप्रदानत्वम् उक्तं भवति अतः अत्र विप्रपदात् न चतुर्थी विप्रपदे न चतुर्थी दानीयः विप्रः दानीयः इति। क्रिययायम् अभिप्रैति सोऽपि संप्रदानम् इति तु मया अस्य अनुशासनस्य व्याख्यानं कृतमेव तथापि कर्मणायम् अभिप्रैति स संप्रदानम् इति सूत्रे अस्ति। पाणिनिविरचितस्य सूत्रस्य स्वरूपं कर्मणायम् अभिप्रैति यतः तत्र संप्रदानपदे सम्यक् प्रदीयते यस्मै तत् संप्रदानम् इति विग्रहं कृत्वा दाधात्वर्थनिरूपितं यद् कर्म तत्कर्म फलभागितया इच्छोद्देश्यं यद् विप्रपदं तस् संप्रदान संज्ञा विहिता। किंतु अकर्मक धातु स्थले यतो हि सूत्रे कर्मणा इति पदमपि विद्यते यह धातुः अकर्मकः तत्र तु कर्म न भवितुमर्हति। अतः तद्धात्वर्थ क्रिया निरूपितं यत् कर्म तत्कर्म फलभागितया इच्छा उद्देश्यस्य संप्रदान संज्ञा यदि उच्यते तदा अकर्मक धातु स्थले संप्रदान संज्ञा न भविष्यति। अतः पत्ते सेते इत्यत्र संप्रदान संज्ञा न स्यात्। अतः सामान्यतया या अकर्मक धातु स्थलेपि संप्रदान संज्ञाकरणाय इदं वार्तिकं रचितं यद् क्रिययायम् अभिप्रैति अत्र क्रिया इति पदं दत्तम्। अतः क्रिययायम् अभिप्रैति तत्र कर्मणायम् अभिप्रैति अत्र क्रिययायम् अभिप्रैति तसेन क्रियया अभिप्रायणस्य विषयः कः पतिरिति। अतः पतिपदस्यापि संप्रदान संज्ञा पत्ते सेते। अग्रिमं च वार्तिकं व अग्रिमं च अनुशासनं विद्यते यजेः कर्मणः करण संज्ञा संप्रदानस्य च कर्म संज्ञा। यज धात्वर्थ क्रिया निरूपितं यद कर्मत्वं तस्मिन् कर्मणि या तस्य कर्मणः करण संज्ञा भवति।
अथ च संप्रदानस्य च कर्म संज्ञा भवति। यथा उदाहरणमति पशुं रुद्राय ददाति। तो पशुं रुद्राय ददाति इत्यत्र दाधात्वर्थ क्रिया निरूपितं कर्मत्वं पशुपदे तद पशु फल विषयक तद पशु फल भागितया इच्छा उद्देश्यता रुद्र पदे। अतः रुद्रस्य संप्रदान संज्ञा पशुपदस्य च कर्म संज्ञा। किंतु अनेन ही अनुशासनेन कर्मवाचकं यत् पदं पशु इति पदं तस्य पशुपदस्य करण संज्ञा कृता। करण संज्ञायाः संजातत्वेन तृतीया पशुना इति। यतः यस्य संप्रदान संज्ञा रुद्रपदस्य तस्य कर्म संज्ञा जाता, अतः द्वितीया विभक्ति आगता। एवं सति पशुना रुद्रम यजते इति वाक्य प्रयोग पशुं रुद्राय ददाति एतदर्थकं यद वाक्यं तद वाक्य समानार्थकं वाक्यं पशुना रुद्रम यजते इति। उभयोः समानार्थकः एव किंतु साधुता उभयोः भवति। अतः पशुं रुद्राय ददाति इत्येतद् समानार्थकं यद् वाक्यं पशुना रुद्रं यजते अस्य वाक्यस्य कथं साधुता भविष्यति इति साधुता संपादनाय वार्तिकम् अनुशासनम् उक्तं यजेः कर्मणः करणसंज्ञा संप्रदानस्य च कर्मसंज्ञा इति। मदीयः समयः संजातः यतो हि अद्य संयोजक महोदयेन कथितं यद् भवतां समयः 6 वादनतः आरभ्य 7 वादनं यावदेव अद्य भविष्यति। श्वः अहं पुनः 6 वादनादारभ्य पाठं नैव पाठयिष्यामि, किन्तु श्वः 5 वादनादारभ्य एव कारक प्रकरणम अध्यापयिष्यामि। यतो हि इतः पूर्वं 6 वादनादारभ्य 8 वादनं यावत् मध्ये कश्चन व्यवच्छेदः नासीत्। तेन कारणेन मदकृते होराद्वयम् आसीत्। येन कारणेन पाठः अधिकः भवति स्म। किंतु अद्य काचित् व्यवस्था जाता यद् 7 अस्ति कश्चन अन्यः कश्चन समयः संगृहीतः, अन्यः कश्चन समयः स्वीकृतः निर्धारितः 7 अतः अद्य अहम् अत्रैव विरमामि। पुनः श्वः 5 अस्मिन् गणे आगमिष्यामि इत्येव उक्त्वा अहं विरमामि। सर्वेषां कृते धन्यवादाः।